ॐ शुक्लाम्बरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ॐ पीताम्बरं करविराजित शङ्खचक्र कौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं प्रतिभावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय। समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समाशिषेवे। गरुडोपरि कालमेघकम्ब्रं विलसत्केलिसरोजपाणिपद्मम् हसितो लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय। स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयिता न वापि पुत्रीः। कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम्। मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम्। स पुनस्त्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या। शतवर्षमथव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः। वनयान समुद्यतोऽपि कान्ताकृतकृत्वज्जननोत्सुकोऽन्यवात्सीत्। निज भर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम्। कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम्। वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै। कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्। इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं
चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्वकर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महेश्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागते प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्क्षियुग्मः समनुः पङ्कजसम्भवाङ्ग जन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखन् निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवत्वदीय वाचा धृतसर्गरसो निसर्गरम्यं भगवन् त्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्न वापि पुत्रीः कपिलं च सुतं त्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः स पुनश्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या
अवतीरित नारतोपतिष्ठः समगात् कर्तममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्तमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया तथौ प्रसादम् स पुनस्त्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिताकुलशङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्य रूपाः वनया समुद्यतोऽपि कान्ता पृथकृत्वज्जननोत्सुको यवात्सीत् निज भर्तृगिरा भवन्नि सेवाति निरतायामथ देवहूत्या कपिलोऽस्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्या वनमेयुषि कर्तमे प्रसन्ने मत सर्वस्वमुपातिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानन्नाम चतुर्दशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानं समनस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः गृहिणच्छाय भवस्तदीयवाचा ऋतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् सगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरिति नारदोपदिष्टः समगात् कर्दममागतिः प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निवृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् सम्पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमतौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवात्सीत्
निजभर्तृगिरा भवन्निषेवानिरतायामथ देवहूत्याम् कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्म तत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाम्बयुजन्मा निजमन्तरमन्तराय हीनम् चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्चाय भवस्तदीयवाचा धृतसर्गरसो निर्सर्गरम्यम् भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपानिपद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्पुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिवृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहृतकृत्वज्जननोत्सुको न्यवात्सीत् निजभर्तृगिरा भवन्निषेवानिरताया मथ देवहूत्या कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्ये कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ
श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः दृहिणीच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसितानवौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलज्ञसुतं स्वमेव पश्चात् स्वकदिञ्चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षं मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया तधौ प्रसादं स पुनस्त्वतुपासना प्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा भयरद्देवपथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहृतकृत् त्वज्जननोत्सुकोऽन्यवात्सीत् निजभद्रगिरा भवन्निषेवा निरताया मतदेव देवहूत्यां कपिलस्त्वमजाय यथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वां परिपाहि मां गतौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः दृहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात्
स्वगतिं चाप्यनुगृह्य निर्गतोऽपूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्याम् भवदीरित नारदोपतिष्ठः समगात्कर्तममाकति प्रतीक्षम् मनुनोपहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्तमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया तथौ प्रसादम् सपुनस्त्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्याम् शतवर्षमधौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्य रूपाः वनयान समुद्यतोऽपि कान्ताहिदकृत्वज्जननोत्सुकोऽन्य वात्सीत् निज भर्तृगिरा भवन्निषेवा निरताय मथ देव देवहूत्याम् कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्म तत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि मां कदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवां गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोलसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन् दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् सपुनस्त्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुको न्यवात्सीत् निज भर्तृगिरा भवन्निषेवा निरताया मतदेव देवहूत्याम् कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्म तत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश
त्वरितं त्वं परिपाहि मां गतौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्थं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं कपिलोपाख्यानम् चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समाश्रिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्री दयिता न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितं नारदोपदिष्टः समगात् कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमतौ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजायथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा
निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरिकालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुष्ये स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागतिप्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्यां कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरिकालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ भो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः
समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् अनुनोपहृताञ्च देवहूतिम् तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्याम् शुश्रूषणया दधौ प्रसादम् स पुनस्त्वतुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ताहितकृत्वज्जननोत्सुकोऽन्यवासीत् निजभद्रगिरा भवन्निषेवा निरतायामथ देवते बहूत्याम् कपिलस्त्वमजायथा जनानाम् प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मक वायुमन्दिरेश त्वरितं त्वं परिपाहि माङ्गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम 14 दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् 14 दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रिग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्तमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलि सरोजपाणिपद्मम् असितो लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्तमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन् दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुशतरूपयामि महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदिष्टः समगात् कर्तममागति प्रदीक्षम् मनुनापहृताञ्च देवहूतिं तरुणीरत्नमवाप्य कर्तमामोऽसौ भवदर्चन निर्वृतोऽपि तस्यां त्रिटशुश्रूषणया दधौ प्रसादं स पुनस्त्वदुपासन प्रभावात् दयिता कामकृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाग वनयान समु
समुद्यतोऽपि कान्ताहितकृत्वज्जनोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरताया मथ देवदेवहूत्यां कपिलस्त्वमजा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्यां वनमेषु कर्तमे प्रसन्ने मत सर्वस्वमुपादिशन् षञ्जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मागधौ कदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्म निजमन्तरायहीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वामयुतं समाशिषे गरुडोपरिकालमेघकम्रं विलसत्केलिसरोजपाणिपद्मम् असितोल्लसिताननो विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या अदीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा विहरद्देवपथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेव भूत्यां कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्तमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि माङ्गदोघात् इति श्रीमन्नारायणीये चतुर्दशं कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयं चतुर्दशं दशकं
कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनम् चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवं स्वामयुतं समासिषेवे गरुडोपरि कालमेघकम्पम् विलसत्केलिसरोजपानि पद्मम् हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय सुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्याम् दृढशुश्रूषणया ददौ प्रसादम् सपनुस्त्वदुपासनप्रभावा दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमथौ व्यतीत्य सोऽयम् नवकन्या समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ता हृतकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्याम् कपिलस्त्वमजायथा जनानाम् प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश परितन्त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते।